अथ स्वस्ति वाचनं हरिः ॐ आनो भदरा क्रतवो जन्तु विश्वतो दवदासो अपरीतास उद्भिदा देवानो जथा सदमिद्वृदे असन्नपरा युवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्जुयातां देवानां गुङ्गरातिरविनो निवर्तताम् देवानां गुंसख्यमुपासे धीमा वयन् देवान् आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहुमहे वयं भागं मित्रमदितिं दक्षमश्रिदम् अर्यमणं वरुणगुं सोममश्विना सरस्वतीना सुभगामयस्करत तन्नो वातो मयो भुवातुभे खजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणोतं धिक्ष्ण्याजुवम् तमीशानं जगतस्तस्थु कस्पदिन्द्रियं जिन्वमवसेहुमहे वयम् उखानो जथा वेदसाम सद्वृदे रक्षिता वायुरदवदः स्वस्ताये स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मरुतः पृश्निमातरः सुवञ्जावानो विदधे कुजगमया अग्निजिह्वा मानवः सूरचक्षुषो विश्वेनो देवा अवसागमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम क्षभिर्जजतरा स्थिरैरङ्गैस्तुष्टुवागुंसस्तनो विर्व्यसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा चतरा नश्चकरा जरसन्तनूनाम् पुतरासो जतरा पितरो भवन्ति मानो मध्यारीरिखतायुर्गन्धो आदितिर्द्यौरदितिरन्तरिक्षमादितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितवम् यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पाशुभ्यः गणानान्त्वा गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वशो मम आहम जानि गर्भधमा त्वमजासि गर्भधम् अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सा सस्यस्वाकाः सुभद्रिकां काम्बीलवासिनीम् श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः।
वाणी हिरण्यगर्भाभ्यां नमः सचीपुरन्दराभ्यां नमः मातृपितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। अथ माङ्गलिकश्लोकः। ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि य पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृस्तो भगवान् मङ्गलायतनं हरिः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुग्रं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं स्मृतेः सकलकल्याणं भाजनं यत्र जायते कोशं तं यं नित्यं व्रजामि शरणं हरिं सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वरा देवादिसन्तु न सिद्धिं ब्रह्मेशा न जनार्दना विश्वेशं माधवं तुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यात् सिद्धये। ॐ